कच्चिदर्थेन वा धर्मम् अर्थं धर्मेण वा पुनः उभौ वा प्रीतिलोभेन कामेन न विबाधसे। अत्र इदानीम् इतः पूर्वं तेन किम् उक्तमासीत्? कच्चिद् गुरूंश्च वृद्धाश्च तापसान् देवतातिथीन् चैत्याश्च सर्वान् सिद्धार्थान् ब्राह्मणांश्च नमस्यसि। इत्युक्ते एतेषां सर्वेषां नमस्कारं करोति खलु, इत्युक्ते एतेषां सर्वेषाम् आदरं करोति खलु इति पृच्छति अत्र। अनन्तरं कच्चिदर्थेन वा धर्मम् अर्थं धर्मेण वा पुनः उभौ वा प्रीतिलोभेन कामेन न विबाधसे। तत्र धर्मः अर्थः कामः मोक्षः इति पुरुषार्थाः चत्वारः। तत्र मोक्षविषये कोऽपि किमपि कर्तुं न शक्नोति, मोक्षस्य पालनं कोऽपि कर्तुं न शक्नोति, मोक्षस्य आचरणं कोऽपि कर्तुं न शक्नोति, तत् अन्ततो गत्वा प्राप्यते तावदेव। किन्तु धर्मस्य आचरणं कर्तुं शक्नोति, अर्थस्य आचरणम् अथवा आचरणम् इत्युक्ते अर्थस्य सम्पादनं रक्षणम् इत्यादि कर्तुं शक्नोति, कामस्य निर्वहणं कर्तुं शक्नोति। अतः एतेषां त्रयाणां विषये इदानीं वदन् अस्ति। कच्चित् अर्थेन वा धर्मम्, अर्थेन धर्मं न विबाधसे खलु। इत्युक्ते अर्थेन धर्मस्य बाधां न जनयति खलु। इत्युक्ते अर्थद्वारा धर्मस्य बाधः न जननीयः, धर्मस्य बाधः न उत्पादनीयः अर्थद्वारा। तथैव धर्मद्वारा अर्थस्यापि बाधः न उत्पादनीयः। इत्युक्ते धर्मस्य नाम्ना अर्थस्य बाधः न जननीयः, तथैव अर्थकारणेन धर्मस्य बाधः न जननीयः। तथैव कामेन धर्मार्थयोः बाधः न जननीयः। इत्युक्ते कामकारणेन धर्मस्य वा अर्थस्य वा बाधः न जननीयः। इत्युक्ते एतेषां त्रयाणामपि सम्यक् पालनं कर्तव्यम्, आचरणं कर्तव्यं, निर्वहणं कर्तव्यम् इति भावः अत्र। अर्थेन धर्मं धर्मेण अर्थं एतौ उभौ अपि कामेन न विबाधसे खलु। एतेषां त्रयाणामपि सम्यक् निर्वहणं कुर्वन् अस्ति खलु। पश्यन्तु, अत्र केवलं धर्मेण अर्थेन धर्मस्य बाधः न जननीयः इति केवलं नोक्तम्, अथवा कामेन धर्मस्य बाधः न जननीयः इति केवलं नोक्तम्, धर्मेण अर्थस्य बाधः न जननीयः इत्यपि उक्तम्। इत्युक्ते धर्मस्य पालनं तथा न स्यात् येन अर्थस्य बाधः जायेत। अतः अर्थः अपि तावानेव मुख्यः, अतः तस्यापि सम्पादनं करणीयं, तस्यापि परिरक्षणं करणीयम् इति वदति। अनन्तरं कच्चिदर्थञ्च कामञ्च धर्मञ्च जयतां वर विभज्य काले कालज्ञ सर्वान् वरद सेवसे। अर्थं धर्मं कामञ्च विभज्य काले विभज्य, काले विभज्य इत्युक्ते यस्मिन् काले धर्मः आचरणीयः तस्मिन् काले धर्मम् आचर्य, यस्मिन् काले अर्थः सम्पादनीयः तस्मिन् काले अर्थं सम्पाद्य, यस्मिन् काले कामः पालनीयः अथवा यस्मिन् काले कामः सेवनीयः तस्मिन् काले कामं सेवित्वा, एतत् सर्वं काले विभज्य। काले विभज्य इत्युक्ते यस्मिन् काले एतत् करणीयं तस्मिन् काले एतत् कृत्वा, हे कालज्ञ, कालज्ञ इत्युक्ते यः कालं जानाति सः कालज्ञः। इत्युक्ते कस्मिन् काले किं करणीयम् इति यः जानाति सः कालज्ञः। हे कालज्ञ। पुनः हे वरद, वरद इति अन्यदेकं विशेषणं। वरदः इत्युक्ते वरं ददाति इति वरदः। इत्युक्ते ये यदिच्छन्ति तेभ्यः तद् यः ददाति सः वरदः इति। पुनः जयतां वर इत्यपि अन्यदेकं विशेषणं।
यः जयति अथवा ये जयन्ति तेषु वरः, वरः इत्युक्ते श्रेष्ठः इत्युक्ते यः सर्वदा जयति तादृशः इति। तत्र जयति इति शब्दस्य अर्थद्वयमस्ति संस्कृते। एकः अर्थः जयति इत्यस्य जयं प्राप्नोति, विन् इत्यर्थः, यथा युद्धे जयं प्राप्नोति, स्पर्धायां जयं प्राप्नोति, एषः जयः भवति एकः, जयः इत्यस्य एषः एकः अर्थः। द्वितीयः जयति इत्यस्य सर्वोत्कृष्टतया तिष्ठति इत्यपि अर्थः अस्ति। सर्वोत्कृष्टतया तिष्ठति इति यथा प्रपञ्चे भारतदेशः जयति इत्यस्य अर्थः भारतदेशः सर्वोत्कृष्टतया तिष्ठति इति। इत्युक्ते किं, तत्र जयति इत्युक्ते युद्धं कृत्वा अन्यैः देशैः सह युद्धं कृत्वा जयति इति अर्थः नास्ति। तत्र सः विषयः भिन्नः, किन्तु अत्र प्रपञ्चे भारतं जयति इत्यस्य अर्थः प्रपञ्चे भारतं सर्वोत्कृष्टतया तिष्ठति इति। तथैव इतिहासपुरुषेषु रामः जयति इत्युक्ते तत्र रामः सर्वोत्कृष्टतया तिष्ठति इत्यर्थः। अतः अत्र जयतां वरः, ये जयन्ति तेषु श्रेष्ठः इत्यस्य उभयथापि अर्थः स्वीकर्तुं शक्यते। इत्युक्ते शत्रुभिः सह युद्धं कृत्वा सर्वदापि एषः जयति, अतः ये जयन्ति तेषु श्रेष्ठः इत्यपि अर्थः स्वीकर्तुं शक्यते। अन्यः अर्थः जनेषु अथवा राजसु ये सर्वोत्कृष्टतया तिष्ठन्ति तेषु एषः श्रेष्ठः इति अपि स्वीकर्तुं शक्यते। एवञ्च जयतां वर इति अपरं सम्बोधनम्। भवान् धर्मम् अर्थं कामञ्च समुचिते काले विभज्य, इत्युक्ते यदा धर्मः पालनीयः तदा धर्मं, यदा अर्थः निर्वहणीयः तदा अर्थं निर्वहेत्, यदा धर्मः पालनीयः तदा धर्मं पालयेत्, यदा कामः सेवनीयः तदा कामं सेवेत इत्येवं रीत्या एतेषां त्रयाणामपि सम्यक् निर्वहणं कुर्वन् अस्ति खलु इति पृच्छति। अनन्तरं कच्चित्ते ब्राह्मणः शर्म सर्वशास्त्रार्थकोविदः आशंसते महाप्राज्ञ पौरजानपदैः सह। कच्चित् ते ब्राह्मणः सर्वशास्त्रार्थकोविदः महाप्राज्ञः शर्म आशंसते खलु इति। शर्म इत्युक्ते सुखम् इत्यर्थः। सुखम् आशंसते, शर्म आशंसते इत्युक्ते सुखम् आशंसते इति। सुखम् आशंसते इत्युक्ते भवतः सुखं भवतु इति भवन्तम् अनुगृह्णाति, आशीर्भिः भवन्तम् अनुगृह्णाति, भवतः सुखं भवतु इति सः किं करोति, आशीर्वादं ददाति इत्यर्थः। किन्तु कः इत्युक्ते ब्राह्मणः, न केवलं ब्राह्मणः इति उक्तमत्र, सः कीदृशः भवति इत्यपि उक्तं। सर्वशास्त्रार्थकोविदः महाप्राज्ञः च, सर्वेषां शास्त्राणाम् अर्थं जानाति, तत्र सः कोविदः। अतः सर्वशास्त्रार्थकोविदः महाप्राज्ञः इत्युक्ते महती प्रज्ञा यस्य सः, अथवा महांश्च असौ प्राज्ञश्च इति वा, महांच असौ प्राज्ञश्च महाप्राज्ञः इत्युक्ते ज्ञानी कश्चित्। तादृशः ब्राह्मणः भवतः सुखं भवतु इति आशंसते खलु इति। तत्र शर्म इति एषः नकारान्त नपुंसकलिङ्गशब्दः, शर्म शर्मणि शर्माणि इति। शर्मा इति यः शब्दः अस्ति सोऽपि नकारान्तशब्दः, किन्तु पुंलिङ्गशब्दः, तत्र सर्नेम् भवति खलु शर्मा इति। तत्र शर्मन् इति सः नकारान्तशब्दः, सामान्यतः ब्राह्मणानां सर्नेम् भवति शर्मा इति।
सः नकारान्त पुंलिङ्गशब्दः शर्मा शर्माणौ शर्माणः इति रूपाणि तस्य। किन्तु अत्र शर्म इति यत् प्रयुक्तं तत् सुखम् इत्यस्मिन् अर्थे विद्यमानं नकारान्तं पदं, नकारान्तः शब्दः। शर्म शर्मणि शर्माणि यथा नाम नामनि नामानि इति तथैव शर्म शर्मणि शर्माणि इति रूपाणि एतस्य। सुखम् इत्यर्थः इत्युक्ते एतादृशः कश्चित् ब्राह्मणः भवतः सुखम् आशंसते खलु। पौरजानपदैः सह न केवलं सः ब्राह्मणः, न केवलं सः ब्राह्मणः एकाकी आशंसते, पौरजानपदैः सह आशंसते खलु। इत्युक्ते सर्वेपि भवतः सुखं भवतु इति आशंसन्ते खलु इति पृच्छति। तथा तैः एषः राजा आशंसनीयः चेत् एतस्य किं प्रजाप्रीतिः अपि तादृशी स्यात्, प्रजावत्सलत्वम् अपि तादृशं स्यात् एतस्य इति एषः भावः। अनन्तरं नास्तिक्यम् अनृतं क्रोधं प्रमादं दीर्घसूत्रताम् अदर्शनं ज्ञानवताम् आलस्यं पञ्चवृत्तिताम् एकचिन्तनमर्थानाम् अनर्थज्ञैश्च मन्त्रणं निश्चितानाम् अनारम्भं मन्त्रस्यापरिरक्षणम् मङ्गलाद्यप्रयोगञ्च प्रत्युत्थानञ्च सर्वतः। कच्चित्त्वं वर्जयस्येतान् राजदोषान् चतुर्दश। बहवः विषयाः उक्ताः। अत्र चतुर्दश अस्तु, अत्र चतुर्दश गुणाः उक्ताः, क्षम्यतां गुणाः न, चतुर्दश दोषाः। एतान् चतुर्दश दोषान् भवान् वर्जयति खलु। एते चतुर्दश दोषाः कदापि यथा नागच्छेयुः तथा भवान् जागरूकः अस्ति खलु इति। केते चतुर्दश दोषाः इति चेत् नास्तिक्यम्। नास्तिक्यम् इत्युक्ते यत्र मम अनुभवः नास्ति तादृशस्य सर्वथा निराकरणम्। उदाहरणार्थं तत्र देवस्य अनुभवः मया न प्राप्तः, तर्हि देवः नास्ति इत्येवं तस्य निराकरणम्। एवम् इत्युक्ते अस्माभिः यस्य अनुभवः न प्राप्तः तस्य सर्वथा निराकरणं यदस्ति तदेव नास्तिक्यम् इति। नास्तिक्यमिति शब्दस्य अन्यस्मिन् अर्थेपि प्रयोगः अस्ति। ज्ञानिनां यः अनुभवः अस्ति तस्य निराकरणं। मया सह अनुभवः न प्राप्तः इति एकेनैव कारणेन अन्यैः ज्ञानिभिः यः अनुभवः प्राप्तः तस्य निराकरणम् इति। तत्र वेदवचनेषु अविश्वासः इत्यपि उच्यते नास्तिक्यम् इत्यस्य अर्थः। इत्युक्ते यः वेदवचनेषु यः विश्वासं न करोति तादृशः नास्तिकः इति। तत्रापि तात्पर्यं तदेव। वेदवचनेषु विश्वासः किमर्थं कर्तव्यः इत्युक्ते ज्ञानिभिः उक्तम् इति कारणेन। ज्ञानिनः ये अनुभवं प्राप्तवन्तः तेषाम् अनुभवेन उक्तानि वचनानि अस्माभिः अनुभवः न प्राप्तः इति एकेनैव कारणेन ते अनुभवाः अस्माभिः न निराकर्तव्याः इति। यः तथा निराकरोति सः नास्तिकः इति। तादृशः स्वभावः नास्तिक्यम् इति। एषः एकः दोषः। द्वितीयः दोषः अनृतम्। अनृतम् इत्युक्ते असत्यकथनं, क्रोधः। अत्र द्वितीयाविभक्तौ अस्ति, सर्वाण्यपि पदानि द्वितीयाविभक्तौ सन्ति। अतः क्रोधं प्रमादम् इत्यादि दीर्घसूत्रताम्। अहमिदानीं प्रथमान्तप्रयोगं करोमि, यतोहि तत्र अन्ते एतत् सर्वं भवान् त्यजति खलु इति अन्ते पृच्छति खलु। अतः
द्वितीया विभक्तौ प्रयोगः कृतः सर्वेषां शब्दानां। क्रोधः एतत्तु ज्ञायते। प्रमादः, प्रमादः इत्युक्ते अजागरूकता इत्युक्ते यत्र अवधानं करणीयं तत्र अवधानस्य अकरणं, तद् स एव प्रमादः। पुनः दीर्घसूत्रता, दीर्घसूत्रता इत्युक्ते अल्पेन कालेन यत् करणीयं तस्य दीर्घकालं यावत् यदि तत्कार्यं न समाप्यते अथवा दीर्घकालं यावत् तत्कार्यं यदि कश्चित् नयति तर्हि सः स्वभावः दीर्घसूत्रता इति। यः तथा करोति सः दीर्घसूत्री इति उच्यते। दीर्घसूत्रता इति सः स्वभावः। एषः अपरः दोषः। ज्ञानवताम् अदर्शनं, ये ज्ञानवन्तः तेषाम् अदर्शनं, तेषाम् अदर्शनम् इत्युक्ते तत्र तैः अमेलनम् इत्युक्ते कश्चित् राजा ज्ञानवद्भिः सह सर्वदा मिलेत्, ज्ञानवतां दर्शनं सर्वदा प्राप्नुयात्, तेषां दर्शनं प्राप्य तेभ्यः ज्ञानमपि प्राप्नुयात्, उपदेशमपि प्राप्नुयात्। अतः ज्ञानवताम् अदर्शनम् इति एकः अपरः दोषः। आलस्यम् इति अपरः दोषः। पञ्चवृत्तिता, पञ्चवृत्तिता इत्युक्ते इन्द्रियपारवश्यम् इति। तत्र पञ्चभिः इन्द्रियैः अथवा पञ्चानाम् इन्द्रियाणां वशः न भवेत् कश्चित्। यदि कश्चित् पञ्चानाम् इन्द्रियाणां वशः भवति तर्हि सः पञ्चवृत्तितां प्राप्तवान् इत्यर्थः। इत्युक्ते तादृशः स्वभावः पञ्चवृत्तिता। अन्यत् पदं प्रयोक्तव्यं चेत् इन्द्रियपारवश्यम्, इन्द्रियपरवशता इत्युक्ते इन्द्रियजयः इत्यस्य विरुद्धः गुणः एषः। इन्द्रियजयः वस्तुतः गुणः, तद्विरुद्धः इति कारणेन एषः दोषः। अनन्तरम् एकचिन्तनम् अर्थानाम्, अर्थानाम् एकचिन्तनम्। एकचिन्तनम् इत्युक्ते एकाकिना चिन्तनम्, एकचिन्तनम्। अर्थानां चिन्तनम् एकेन न करणीयम्, अनेकैः मिलित्वा करणीयम्। अतः अर्थानाम् एकचिन्तनम् इति एषः दोषः। अनर्थज्ञैश्च मन्त्रणम्, एषः अपरः दोषः। ये अनर्थज्ञाः, अनर्थज्ञाः इत्युक्ते अर्थज्ञाः न इत्यर्थः। ये अनर्थं जानन्ति ते अनर्थज्ञाः इति न, ये अर्थं न जानन्ति ते अनर्थज्ञाः। तर्हि अनर्थज्ञैः सह मन्त्रणम् इत्युक्ते तैः सह मन्त्रणं न कुर्यात्, तैः सह गुप्तसमालोचनं न कुर्यात्। ये अर्थज्ञाः तैः सह एव गुप्तसमालोचनं करणीयम्। अतः अनर्थज्ञैः सह मन्त्रणम् इत्येतत् अपरः दोषः। निश्चितानाम् अनारम्भः, यत् कार्यं निश्चितम् अथवा यानि कार्याणि निश्चितानि तेषाम् अनारम्भः। केवलम् एवं करणीयमिति निश्चयः कृतः किन्तु कार्यारम्भः नैव क्रियते इत्येषोऽपि दोषः। तत्र कदाचित् सभासु अथवा तत्र मीटिंग इत्यादिकं राजनेतॄणां यत् प्रचलति तत्र यः निर्णयः स्वीकृतः केवलं तत्र एवं क्रियते इति निर्णयः स्वीक्रियते अथवा एवं वयं कुर्मः इति प्रतिज्ञा क्रियते किन्तु कार्यस्य आरम्भः न क्रियते इत्येषोऽपि कश्चन दोषः। निश्चितानाम् अनारम्भः इत्येषः दोषः। मन्त्रस्य अपरिरक्षणम्, मन्त्रः इत्युक्ते गुप्तसमालोचनं यत् कृतं तस्य अपरिरक्षणं, तस्य परिरक्षणं यत् न क्रियते तत् अपि कश्चन दोषः। अनन्तरं मङ्गलाद्यप्रयोगञ्च, मङ्गलाद्यप्रयोगः इत्युक्ते मङ्गलकार्याणाम् अकरणं। मङ्गलकार्याणि सर्वदा करणीयानि राज्ञा, तस्य अकरणमेव मङ्गलादि अप्रयोगः। प्रत्युत्थानञ्च सर्वतः, प्रत्युत्थानम् इत्युक्ते
प्रत्युत्तिष्ठति इत्युक्ते तत्र आङ्ग्लभाषायाम् अटेण्ड् करोति इति वदामः खलु, सः अर्थः। सर्वतः प्रत्युत्थानं राज्ञा न करणीयं, सोऽपि कश्चन दोषः इत्युक्ते यः कोऽपि आगच्छति चेत् तेन सह यदि राजा मिलति तर्हि सः गुणः न भवति, अपि तु सः दोषः भवति। अतः सर्वतः प्रत्युत्थानम् इत्यपि दोषः एव। इत्युक्ते सर्वेभ्यः अपॉइंटमेंट ददाति इत्येषोऽपि दोषः। इत्येते चतुर्दश अभवन् खलु। अस्तु, अहं गणनां न कृतवान्, तत्र यद्यदुक्तं तत्सर्वम् उक्तवान् तावदेव। कच्चित्त्वं वर्जयस्येतान् राजदोषान् चतुर्दश, एतान् चतुर्दश राजदोषान् त्वं वर्जयसि खलु। इत्युक्ते एतान् दोषान् भवान् त्यजति खलु अथवा त्यक्तवान् खलु इति। एते दोषाः कदापि यथा नागच्छेयुः तथा भवान् जागरूकः अस्ति खलु इति पृच्छति। अनन्तरं दश पंच चतुर्वर्गान् सप्तवर्गञ्च तत्त्वतः अष्टवर्गं त्रिवर्गञ्च विद्यास्तिस्रश्च राघव। इन्द्रियाणां जयं बुद्ध्या षाड्गुण्यं दैवमानुषं कृत्यं विंशतिवर्गञ्च तथा प्रकृतिमण्डलम्। यात्रादण्डविधानञ्च द्वियोनिसन्धिविग्रहौ कच्चिदेतान् महाप्राज्ञा यथावत् अनुमन्यसे। एतावत् भवान् पालयन् अस्ति खलु इति। एतत्तु तत्र दशवर्गाः इति उक्तं। ते दशवर्गाः के इति अत्र श्लोके नोक्तम्, अत्र अस्माभिः व्याख्याने दृष्ट्वा ज्ञातव्यं भवति। तथैव पञ्चवर्गाः इति उक्तं, चतुर्वर्गाः इति उक्तम्, एते सर्वे के इति नोक्तम्। तत्र व्याख्याने पश्यामः। दशवर्गाः इत्युक्ते मृगयाक्षादिवास्वापः, मृगयात्रा इति वा मृगया अक्षा इति वा तत्र स्पष्टं न ज्ञायते। दिवास्वापः, परिवादः, स्त्रियो मदः, तौर्यत्रिकं वृथाट्या च कामयो दशको गणः। तत्र दश अभवन् वा इति पश्यामि। तदानीं तत्र मृगया अक्षा दिवास्वापः परिवादः स्त्रियो मदः तौर्यत्रिकं वृथाट्या कामजः। अस्तु, मृगया अक्षा इति प्रायः तथा अस्ति तत्र। अस्तु, एते दश वर्जनीयाः विषयाः। मृगया इत्युक्ते किम् अन्यत् किं पदं तत्र अरण्यप्राणिनां तत्र हननार्थं गच्छन्ति खलु, हण्टिङ्ग् इति आङ्ग्लभाषायाम् उच्यते, तदेव मृगया इति। राज्ञां सामान्यतः तस्मिन् काले राज्ञाम् अतीव प्रियकरः विषयः आसीत्, तेषां रुचिकरः विषयः आसीत् मृगया इति। प्रायः सर्वेपि राजानः कुर्वन्ति स्म। कदाचित् तत्र अरण्ये विद्यमानानां दुष्टप्राणिनाम् अथवा क्रूरप्राणिनां संख्या अधिका भवति चेत् ते प्राणिनः कदाचित् ग्रामम् अपि आगत्य पीडयन्ति चेत् तदानीं तेषां निग्रहार्थं राज्ञा मृगया करणीया भवति। किन्तु कदाचित् केषाञ्चित् राज्ञां सः
अतीव रुचिकरः विषयः। कदाचित् व्यसनम् अपि भवति स्म। तादृशं व्यसनं यदस्ति तस्य अत्र निराकरणं क्रियते, अथवा तत् न भवेत् तस्य निषेधः क्रियते, तत् न भवेत् इत्युच्यते। अनन्तरम् अक्षा इति प्रायः अक्षक्रीडा इति चिन्तयामि। द्यूतक्रीडा, अक्षक्रीडा इत्युक्ते द्यूतक्रीडा। अनन्तरं दिवास्वापः, दिने निद्रा न कर्तव्या इति। परिवादः, परिवादः इत्युक्ते परितः वादः परिवादः इति। तात्पर्यं किम् इत्युक्ते तत्र गॉसिप् इति वदन्ति खलु आङ्ग्लभाषायां, तदेव। अनुचितं सम्भाषणं, व्यर्थं सम्भाषणं, यद् वयं न जानीमः तादृशविषयेषु सम्भाषणम्, एष एव परिवादः। अथवा अन्येषां विषये वृथा आरोपं कृत्वा यत् सम्भाषणं क्रियते तादृशं परिवादः। एषोऽपि कश्चन अत्र दशसु दोषेषु एतदपि अन्तर्भवति। स्त्रियः मदः, स्त्रियः मदः इत्युक्ते स्त्रीचापल्यं। तौर्यत्रिकं, तौर्यत्रिकम् इत्युक्ते गीतं वाद्यं नृत्यम् इति उच्यते। इत्युक्ते एतत् सर्वं सम्पूर्णतया वर्जनीयम् इति नोक्तं। यथावत् अनुमन्यसे इत्यन्ते तत्र किं वदति सः, यथावत् अनुमन्यसे खलु इति। एतेषां सर्वेषां समुचितरीत्या निर्वहणं करोति खलु इति। इत्युक्ते तत्र वाद्यनृत्यगीतादिषु सर्वदापि मग्नः न भवेत्, सः तु सर्वदापि प्रजाचिन्तनं कुर्यात्। मध्ये मनोरञ्जनार्थम् एतत् सर्वं क्रियते, तत्तु सम्यक् एव। तत्र तत् करणीयम् इत्यपि उक्तं, यथा चाणक्यस्य अर्थशास्त्रेपि तथा उच्यते। राज्ञा एवं कदाचित् नृत्यं द्रष्टव्यं, सङ्गीतं श्रोतव्यं, वाद्यं श्रोतव्यम् इति उच्यते वस्तुतः। अतः अत्र यथावत् अनुमन्यते इति अन्ते यदुक्तं तद् अत्र अत्यन्तं मुख्यम्। इत्युक्ते यथोचितं तस्य पालनम्, अनुसरणम् अथवा तस्य सेवनं, तस्य उपभोगः इत्येतत् करोति खलु इति। तौर्यत्रिकं जातं। वृथाट्या, वृथाट्या इत्युक्ते वृथा अटनम् इत्यर्थः। कामजः दशकः गणः। कामजः इत्युक्ते कामेन उत्पन्नं यत्किमपि, तत्र क्रोधः स्यात्, मोहः स्यात्, लोभः स्यात्, यः कोऽपि स्यात्, केवलं कामजः इत्युक्तं तत्र तादृशं यत्किमपि स्वीकर्तुं शक्यते इति अहं चिन्तयामि। यतोहि अत्र विवरणं नोक्तम् इति कारणेन मया इदानीम् एतावदेव वक्तुं शक्यते। एते दश भवन्ति, एतेषां दशानां कश्चन गणः भवति। एते एव दशवर्गाः। एतेषां यथावत् सेवनं करणीयम्। अनन्तरं चतुर्वर्गाः इति अस्ति। चतुर्वर्गाः इत्युक्ते यद् वयं जानीमः, धर्मः, अर्थः, कामः, मोक्षः। क्षम्यतां, चतुर्वर्गः इति सः, ते तु चत्वारः पुरुषार्थाः। अत्र चतुर्वर्गः इत्युक्ते साम, दानं, भेदः, दण्डः इति चत्वारः उपायाः। एते एव चतुर्वर्गाः इति अत्र उक्तम्। एतेषामपि पालनं करणीयम्। पञ्चवर्गाः, पञ्चवर्गाः इत्यपि तत्र मध्ये उक्तम्। पञ्चवर्गाः इत्यस्य पञ्चविधं रक्षणम् इत्यर्थः। तत्र दुर्गस्य निर्माणं कृत्वा, दुर्गः इत्युक्ते फोर्ट् इति यदुच्यते, तस्य दुर्गस्य निर्माणं कृत्वा नगरस्य रक्षणं करणीयम् इति। सः दुर्गः कीदृशः स्यात्, पञ्चविधः भवितुम् अर्हति इति तत्र उक्तं। के के इति चेत् औदकं, पार्वतं, वार्क्षम्, ऐरिणं, धान्वनं तथा इति दुर्गं पञ्चविधं पञ्चवर्ग उदाहृतः इति तत्र व्याख्याने।
दुर्गः एवं पञ्चविधः भवितुमर्हति। औदकः औदकम् औदकम् इत्युक्ते जलनिर्मितः दुर्गः। दुर्गः अत्र इति दुर्गं पञ्चविधम् अस्तु। तत्र दुर्गम् इति नपुंसकलिङ्गशब्दः प्रयुक्तः। उदकेन निर्मितं दुर्गम् इत्युक्ते तत्र परिखा इत्यपि वदन्ति। इत्युक्ते किञ्चित् तत्र कन्दकं निर्माय तत्र जलं पूरयित्वा, इत्युक्ते नगरं परितः तत्र मकरादीन् प्राणिनः तत्र पालयन्ति। इत्युक्ते तत् तीर्त्वा कोऽपि शत्रुः अनुक्षणम् आगन्तुं न शक्नोति। इत्युक्ते यः आगच्छति तस्य विषये तत्र अवधानं कर्तुं शक्यते। स्वेच्छानुसारं कोऽपि आगन्तुं न शक्नोति। अतः जलदुर्गः इति तादृशः। अनन्तरं पार्वतम् इत्युक्ते गिरिदुर्गः। इत्युक्ते परितः पर्वतः अस्ति चेत् स एव दुर्गं तदेव दुर्गं भवितुमर्हति। इत्युक्ते पर्वतानां मध्ये यदि नगरनिर्माणं क्रियते तर्हि परितः विद्यमानाः पर्वताः एव दुर्गमिव तत्र रक्षणं ददाति। इत्युक्ते बाह्यः शत्रुः कोऽपि अनायासेन आगन्तुं न शक्नोति इति। एतेषां दुर्गाणां प्रयोजनं किम् इति चेत् शत्रुः अनायासेन आगन्तुं न शक्नुयात्, तदेव तस्य प्रयोजनं। शत्रवः आगच्छन्ति चेदपि तेषां निग्रहः कर्तुं शक्येत। अतः पार्वतं दुर्गं, पर्वतनिर्मितं पार्वतम्, उदकनिर्मितम् औदकम्। अनन्तरं वार्क्षम् इत्युक्ते वृक्षनिर्मितम्। इत्युक्ते तत्र वननिर्माणं परितः कृतं चेत् तद्वनम् अतिक्रम्य शत्रवः अनायासेन आगन्तुं न शक्नुवन्ति। अतः नगरं परितः वनदुर्गम् अपि निर्मातुं शक्यते। तत्र वनदुर्गम् इत्युक्ते तत्र वृक्षाः भवन्ति। अतः एव वार्क्षं दुर्गम् इति उक्तं। वृक्षस्य इदं वार्क्षम् इति। यथा उदकस्य इदम् औदकं तथैव वृक्षस्य इदं वार्क्षं। तथा ऐरिणं, तत्र ईरिणम् इत्युक्ते तत्र सस्यरहितः प्रदेशः इति। यथा वयं मरुभूमिः इति वदामः, डेसर्ट् इति यदस्ति मरुभूमिः इति, तादृशः प्रदेशः। तस्यापि अतिक्रमणं कृत्वा अनायासेन आगन्तुं न शक्नुवन्ति शत्रवः। अतः तदपि एकविधं दुर्गम्। धान्वनम् इत्युक्ते तत्र धनुषा निर्मितं। धान्वनः इत्युक्ते वस्तुतः धनुर्धारिणः इत्यर्थः। इत्युक्ते तान् तत्र परितः नियोज्य ते यथा दुर्गस्य रक्षणं कुर्युः तथा, दुर्गस्य इत्युक्ते ते एव दुर्गमिव कार्यं कुर्वन्ति। नगरं परितः तेषां तत्र नियुक्तिः भवति, दुर्गमिव ते स्वयं नगरस्य रक्षणं कुर्वन्ति। इत्येवं रीत्या पञ्चविधानि दुर्गाणि भवन्ति। एतत् सर्वं भवान् सम्यक् निर्वहति खलु इति। अनन्तरं सप्तवर्गञ्च, पुनः अत्र सप्तवर्गः इति। सप्तवर्गः इत्युक्ते राज्यस्य सप्त अङ्गानि। एतदत्यन्तं मुख्यम्, एतदत्यन्तं प्रसिद्धमपि, राज्यस्य सप्त अङ्गानि इति। राज्यस्य सप्त अङ्गानि कानि इति चेत् स्वामी, अमात्यः, राष्ट्रं, दुर्गः, दुर्गं, सर्वत्र दुर्गम् इति नपुंसकलिङ्गशब्दः एव प्रयुक्तः। दुर्गं, कोशः, बलं, सुहृत् इति एतानि सप्त अङ्गानि भवन्ति। स्वामी इत्युक्ते राजा। इदानीं कुत्रापि शासनं भवेत्, प्रभुत्वं भवेत् इत्युक्ते तत्र स्वामी अपेक्षितः। वयम् एतद्वयम् इदानीं तत्र एकः देशः इति चिन्तयामः चेत् तत्रापि एतस्य अन्वयं कर्तुं शक्नुमः। देशः कश्चित् यदा भवति तदानीं तस्य देशस्य कश्चित् नायकः भवेत्, स्वामी भवेत्।
सः राजा वा भवतु मन्त्री वा भवतु आहत्य राष्ट्रस्य सर्वोच्चनायकः कश्चित् भवेत्, सः स्वामी। अनन्तरम् अमात्यः इत्युक्ते मन्त्री, इत्युक्ते तत्र देशाय यद्यदपेक्षितं तादृशं चिन्तनं कृत्वा ये कार्यं कुर्वन्ति, एक्सिक्यूट् कुर्वन्ति, तादृशाः अमात्यः। अपि च राष्ट्रं, राष्ट्रम् इत्युक्ते तत्र निश्चितः कश्चन भूभागः भवेत्, निश्चिता काचित् भूमिः भवेत्, एतावत् राष्ट्रम् इति। इत्युक्ते देशस्य कश्चन भागः एषः एतेन राष्ट्रेण सम्बद्धं वा अथवा भिन्नराष्ट्रेण सम्बद्धं वा इत्येवं भ्रमः न स्यात्, निश्चिता काचित् भूमिः स्यात्। उदाहरणं वक्तव्यं चेत् तत्र अरुणाचलप्रदेशः चीनादेशस्य वा भारतदेशस्य वा इति भ्रमः न भवेत्, कस्य देशस्य इति निश्चितं स्यात्, इदं भारतस्य भूमिः वा न वा इति। तथैव तत्र POK इति यदस्ति, पाक ऑक्युपैड् काश्मीर् इति, तद् वस्तुतः भारतस्य वा पाकिस्तानस्य वा इति तत्र भ्रमः न भवेत्। भारतस्य चेत् भारतस्य एषः भूभागः भारतस्य, अथवा यस्य कस्यापि देशस्य, एतस्य देशस्य एषः भूभागः इत्येतत् निश्चितं स्यात्। तत्र राष्ट्रम् इत्युक्ते तत्र एतत् सर्वम् अन्तर्भवति। अनन्तरं दुर्गकोशौ, दुर्गः कोशश्च। दुर्गः इत्युक्ते इदानीं पूर्वं यदुक्तं तत् नगरं परितः इत्युक्तम्, अत्र तु इदानीं राज्यं परितः इत्युक्ते राज्यस्य रक्षणार्थं क्रियमाणं किञ्चित् क्रियमाणा काचित् व्यवस्था। तत्र देशस्य सीमा इति भवति खलु, तत्र सीमायां तत्र रक्षणव्यवस्था भवेत्। तत्र दुर्गम् इत्यस्य महत्त्वं तदेव, तत्र राष्ट्रस्य सीमा या भवति तस्यां सीमायां राष्ट्रस्य रक्षणार्थं व्यवस्था भवेत्, तदेव दुर्गम् इति। कोशः, कोशः इत्युक्ते राष्ट्रस्य देशस्य ट्रेजरी इति यद् उच्यते तद् भवेत्, तस्य राष्ट्रस्य धनं स्यात्, सम्पत् स्यात्। अनन्तरं बलं, बलम् इत्युक्ते सैन्यम्, एतत्तु अत्यन्तं मुख्यं, राष्ट्रस्य रक्षणार्थं सैन्यं स्यादेव, तदेव बलम् इति अत्र उक्तम्। सुहृत्, सुहृद् इत्युक्ते मित्रराष्ट्राणि इत्यर्थः, अथवा राज्यं चेत् मित्रराज्यानि। तत्र तु इदानीं वयं राष्ट्रदृष्ट्या चिन्तनं कुर्मः चेत् मित्रराष्ट्राणि। यदि किमपि एकं राष्ट्रं सुरक्षितं स्यात् तर्हि तस्य राष्ट्रस्य मित्रराष्ट्राणि स्युः कानिचन। शत्रुराष्ट्राणि भवन्ति किन्तु मित्रराष्ट्राणि अपि स्युः, कैश्चित् राष्ट्रैः सह मित्रत्वम् अपि स्यात्, तदेव सुहृत् इत्युच्यते। सुहृद् इत्युक्ते तत्र व्यक्तिगतरूपेण यानि मित्राणि भवन्ति अथवा ये सुहृदः भवन्ति तेषां विषये अत्र नोच्यते। सुहृद् इत्युक्ते सुहृद् राष्ट्रं, मित्रदेशः इत्यर्थः। इति एतानि राज्यस्य 7 अङ्गानि, इत्युक्ते एतानि 7 मिलित्वा एकं शासनं भवति। सप्तवर्गञ्च तत्त्वतः अष्टवर्गं त्रिवर्गञ्च विद्याः तिस्रश्च राघव। अष्टवर्गं त्रिवर्गञ्च, इदानीं पुनः अष्टवर्गः कः इति द्रष्टव्यम्। पैशून्यं, साहसं, द्रोहम्, ईर्ष्यासूयार्थदूषणं, वाग्दण्डयोश्च पारुष्यं, क्रोधजोऽपि गणः अष्टकः। पैशून्यं, पैशून्यम् इत्युक्ते दीनत्वं,
क्षम्यतां पैशून्यम् इत्युक्ते कृपणत्वं पिशुनः इत्युक्ते कृपणः इत्यर्थः तथैव कञ्जूस् इति वदन्ति खलु तदेव पैशून्यमिति सः स्वभावः तथैव साहसं साहसम् इत्युक्ते तत्र अनुचितकार्येषु साहसं द्रोहं द्वितीयाविभक्तौ अस्ति अत्र द्रोहः इत्युक्ते अन्येषाम् अपकारः ईर्ष्या असूया अर्थदूषणं तत्र ईर्ष्या इत्यपि उक्तम् असूया इत्यपि उक्तम् एतयोः मध्ये कश्चन भेदः अस्ति ईर्ष्या इत्युक्ते असहना इत्यर्थः इदानीम् आधुनिकभाषायां वयम् इन्टालरेन्स् इति यद् वदामः तदेव ईर्ष्या इत्युक्ते असूया इत्युक्ते गुणेषु दोषाविष्करणम् इत्युक्ते अन्येषु बहवः गुणाः सन्ति तेषु यदि कश्चित् दोषमेव अन्विष्यति दोषान्वेषणमेव यदि कश्चित् करोति तर्हि तादृशः स्वभावः तत्र दोषस्यैव अन्वेषणम् इति यः स्वभावः अस्ति सः स्वभावः एव असूया इति अर्थदूषणम् अन्येषाम् अर्थस्य दूषणं दूषणम् इत्युक्ते तत्र तेषां हानिः अथवा तेषां नाशनम् इति वाग्दण्डयोश्च पारुष्यं वाक्पारुष्यं दण्डपारुष्यं च वाक्पारुष्यम् इत्युक्ते अतीव कटुवचनानां प्रयोगः यैः वचनैः अन्येषां दुःखं जायेत तादृशानां कटुवचनानां प्रयोगः वाक्पारुष्यम् इति तथैव दण्डपारुष्यं दण्डः अतीव परुषः न भवेत् दण्डः अतीव तीक्ष्णः न दण्डः इत्युक्ते तत्र पनिश्मेण्ट् इति तत्र पारुष्यं न भवेत् अतः दण्डयोः दण्डस्य पारुष्यम् इत्यपि कश्चन दोषः क्रोधजोऽपि गणः अष्टकः क्रोधजः इति तत्र दशवर्गः इत्यत्रापि आसीत् अत्रापि उक्तमस्ति इत्युक्ते क्रोधेन उत्पन्नं यत्किमपि भवितुमर्हति तत्र पूर्वं कामजः इति उक्तं क्रोधजः इति न क्षम्यतां पूर्वं कामजम् इति उक्तम् अत्र क्रोधजम् इति क्रोधेन यत् जायते तत् यत्किमपि भवितुमर्हति एतेषां निवारणं करणीयम् इति तात्पर्यम् अत्र अनन्तरं त्रिवर्गः इत्युक्ते धर्मार्थकामाः मोक्षं विहाय अन्ये त्रयः किमर्थं मोक्षः त्यक्तः इत्युक्ते मोक्षस्य विषये वयम् इदानीं किमपि कर्तुं न शक्नुमः वयं धर्मस्य पालनं कर्तुं शक्नुमः अर्थस्य निर्वहणं कर्तुं शक्नुमः कामस्य निर्वहणं कर्तुं शक्नुमः मोक्षस्य विषये अस्माकम् इदानीं मोक्षस्य उपरि किमपि नियन्त्रणं नास्ति मोक्षविषये अस्माकम् इदानीं कोऽपि अधिकारः नास्ति इति कारणेन मोक्षः तत्र नोक्तः अतः धर्मः अर्थः कामश्च एते त्रयः त्रिवर्गः इत्यत्र एते त्रयः अन्तर्भवन्ति विद्याः तिस्रः विद्याः इत्युक्ते त्रयी वार्ता दण्डनीतिः इति त्रयी इति एका विद्या वार्ता इति अपरा विद्या दण्डनीतिः इति तृतीया विद्या त्रयी इत्युक्ते वेदः वार्ता इत्युक्ते कृष्यादि इति अत्रैव उक्तं व्याख्याने कृषिः इत्युक्ते कृषिः गोरक्षा वाणिज्यम् इत्येतानि सर्वाणि तत्र वार्ता इत्यत्र अन्तर्भवन्ति इत्युक्ते अर्थस्य उत्पादनार्थं तत्र राज्ञा किं करणीयं तत्र कोशः इत्युक्तं खलु कोशः इत्युक्ते राष्ट्रे यत् सम्पद् भवति तत् कथम् उत्पद्यते इत्युक्ते एतेषां द्वारा उत्पद्यते इत्युक्ते कृषिद्वारा उत्पद्यते तथैव गोरक्षाद्वारा उत्पद्यते वाणिज्यद्वारा उत्पद्यते अतः वार्ता इत्यत्र एते सर्वे अन्तर्भवन्ति
तथैव दण्डनीतिः। दण्डनीतिः इत्युक्ते तत्र वस्तुतः दण्डनीतिः इति शब्दस्य सम्पूर्णं राज्यशास्त्रम् इति तत्र अर्थः भवति। इत्युक्ते राज्ञा ज्ञातव्यः विषयः एषः। तत्र राज्यनिर्वहणं कथम् इत्यपि भवति, तथैव अर्थनिर्वहणं कथं, राज्यशास्त्रम् अर्थशास्त्रं च इत्येतद्वयं मिलित्वा तत्र दण्डनीतिः इति सामान्यतः उच्यते। इति एताः तिस्रः विद्याः एतेषां किं वदति अन्ततो गत्वा यथावत् अनुमन्यसे खलु इति। इत्युक्ते एतेषां सर्वेषां यथोचितं निर्वहणं कुर्वन्नस्ति खलु इति। अस्तु, अत्र कोऽपि सन्देहः अस्ति चेत् पृच्छन्तु। तत्र सन्देहाः कति सन्ति इति दृष्ट्वा अग्रिमम् इदानीं वक्तव्यं वा न वा इति पश्यामि। यतोहि अग्रिमश्लोकः आरब्धः चेत् तत्रैव कदाचित् 10 निमेषाः अपेक्षिताः भवेयुः। अतः इदानीं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। महोदय, तत्र आशंसते इति शंस धातुतः वा? हा, सत्यं। शंसति इति वस्तुतः अस्ति प्रयोगः। आशंसते इति अत्र आत्मनेपदी प्रयोगः कृतः। अन्यं पदम् अपि अन्यः धातुः अपि अस्ति खलु, शास् इति। यथा आशासे इति वदामः, शास् इच्छायाम् इति। तत्र आशास्ते, आशास्ते, आशासाते, आशासते इति तद्भिन्नमेव। आशंसति इति एतद् भिन्नं। शंसति इति यत् क्रियापदं तस्य तत्र आङ् इति उपसर्गः। तत्र लौकिकसंस्कृते आत्मनेपदी भवति वा इति न जानामि। अत्र तु आत्मनेपदी प्रयोगः कृतः। अन्यत् किमपि अस्ति वा? शंस धातु इच्छायाम् आत्मनेपदी एव। प्रशंसते अपि शंसति इति आत्मनेपदी वा? शंस इच्छायाम् आत्मनेपदी सकर्मक। किं रूपं तस्य? आशंसते, आशंसते, आशंसेते, आशंसन्ते लटिरूपम्। आङ् इति उपसर्गरहितं रूपं नास्ति वा? नास्ति। अस्ति, शंसति इति अस्ति परस्मैपदी। शंसति भिन्नं धातु वा? न, तत्र कदाचित् सदृशाः धातवः भवितुम् अर्हन्ति। शासु इति धातुः अस्ति। तत्र शास्ति, शिष्टः, शासति। रूल् न रूल् और शिक्षा। सत्यं सत्यं, तद्भिन्नं। शंसति इत्यपि अस्ति। धातुद्वयमस्ति। शंस् धातुद्वयमस्ति। तत्र शंसति, शंसति, प्रशंसति इति तदस्ति। शंस् इच्छायाम् आत्मनेपदी, शंस् स्तुतौ परस्मैपदी। न, तत्र शंस् इच्छायाम् इत्यस्य किं रूपम्? आत्मनेपदी आशंसते। इत्युक्ते केवलं आङ् उपसर्ग सहित रूपम्। न, उपसर्गरहितं रूपं नास्ति वा तस्य? नास्ति, जालमध्ये नास्ति। अस्तु।
maybe स्तुतौ शम्स स्तुतौ तत् परस्मैपदी शंसति शंसति शंसतः शंसन्ति। तर्हि तत्र प्रशंसति इत्यादिषु विद्यमानं यत् क्रियापदं तत् शंसति इति परस्मैपदी क्रियापदम्। इत्युक्ते शंसु स्तुतौ इति धातुः तस्य शंसति इति क्रियापदरूपं, प्रशंसति इत्यादि इति प्रायितुपसर्गसहितं रूपं। द्वयमपि भ्वादिगण एव गणे एव। सत्यं सत्यं भ्वादिगणः एव। अत्र तर्हि आशंसते इति यदस्ति तत् शंसु इच्छायामिति। इत्युक्ते विश् इति वयं यद् वदामः अथवा ब्लेस्सिङ्ग् विशिङ्ग् इति यद् वदामः तदेव तत्र तस्मिन् अर्थे आशंसते इति। सर्वदापि आङ् इति उपसर्गपूर्वकः एव भवति तर्हि सः धातुः। अस्तु। अन्यत् किमपि? राजनीति and शासन नियमः। अत्र व्याख्याने एते ये श्लोकाः सन्ति ते सर्वेपि तत्र विविधेषु धर्मशास्त्रेषु विद्यमानानि वाक्यानि। अतः एतत् सर्वं ज्ञातव्यं चेत् अस्माभिः धर्मशास्त्रमेव पठनीयं भवति। व्याख्यायां प्रमादः अनवधानता अवधानता अनवधानता अनवधानता सत्यम् अनवधानता तदेव प्रमादः इत्युक्ते। अवधानत्वम् इत्युक्ते अवेर्नेस् इति तस्य विरुद्धम् अवधानरहितत्वम्। यथा इदानीं तत्र कार्ये प्रमत्तः इत्युक्ते कार्ये यः अवधानं न कृतवान् तादृशः इत्यर्थः। कार्ये यः अवधानं न करोति अथवा न कृतवान् तादृशः कार्ये प्रमत्तः इति।
अव and दुधान्य धारण पोषणे और न अव इत्येव उपसर्गः। अव उपसर्ग धा धा दुधान्य सत्यं धारण। सत्यं okay. सत्यं। So समाधानम् अपि समाधान हा सत्यं तस्यैव धातोः रूपं। धातोः रूपम्। okay. सम् आङ् इति उपसर्गद्वयं तत्र। समादधाति अथवा समाधत्ते इति क्रियापदम्। अस्तु महोदय। प्रणिधानम्। ओके प्रणिधानम् अर्थः तस्य मीनिंग प्रणिधानम् इत्युक्ते प्रणिदधाति प्रकर्षेण स्थापयति इत्यर्थः। इत्युक्ते मनसः प्रकर्षेण स्थापनम् इत्यर्थः। यथा तत्र ईश्वरप्रणिधानम् इत्यस्ति खलु। ईश्वरे मनसः प्रकर्षेण स्थापनम्। निदधाति इत्युक्ते स्थापयति, निधानम् इत्युक्ते स्थापनम्, प्रणिधानम् इत्युक्ते प्रकर्षेण स्थापनम् इति। अन्येषां प्रश्नाः न सन्ति खलु? धन्यवादः। अस्तु, प्रश्नाः यदि न सन्ति तर्हि समापयितुं शक्नुमः। एकक्षणम्। तत्र एषा नोयमी भगिनी किमपि प्रेषितवती, अवधानं समाधानं प्रणिधानं तथैव च इति अमरकोशे अस्ति इति। धन्यवादः। पठितुं शक्नुवन्ति खलु सर्वे? तत्र अत्र चैट् मध्ये स्थापितवती। धन्यवादः। सम्यक्। तर्हि शान्तिमन्त्रेण समापयामः। इतोपि एकस्यां कक्षायां वयम् एतं सर्गं समापयितुं शक्नुमः। तदनन्तरं किम्? तदनन्तरं किमपि चिन्तनं प्रचलति। बहूनि काव्यानि सन्ति मम मनसि, बहवः विषयाः सन्ति। पश्यामः, अग्रिमकक्षायां पश्यामः। यत् कोऽपि भवान् चिन्तयति प्रारम्भं करोतु। आमाम् आम्। अस्तु, शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः।
शुभरात्रिः सर्वेभ्यः। शुभरात्रिः। धन्यवादः। धन्यवादः महोदय। बहवः धन्यवादाः। धन्यवादः महोदय। शुभरात्रिः। धन्यवादः। शुभरात्रिः। शुभरात्रिः।